पादो जङ्घे दशमुखान्तका पादौ विविनाशीतं पातो रामोऽखिलं वपो। सीतां रामबलोपेतां रक्षाय सकृति पटे सचिरयु सुखी पुत्री विजयी विनयी भवेत्। स्वाहा। आता संजीवनी मंत्र, संजीवनी मंत्र। महामृत्युंजय मंत्र 11 वेळा सर्वांनी बोलायचा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात्। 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 संजीवनी मंत्र। असे चिरंजीवंत सर्वप्रजापतिषु प्रकृतिचंद आयुष्य देवता जपिन ओम आयुर्वेद कल्पदाकु। स्वाहा। ओम प्रायोजन कल्पदाकु। ओम अपानोयजन कल्पदाकु। स्वाहा। ओम व्यानोयजन कल्पदाकु। स्वाहा। ओम उदानोयजन कल्पदाकु। ओम समानोयजन कल्पदाकु। ओम चक्षुर्यजन कल्पदाकु। ओम श्रोत्रयजन कल्पदाकु। स्वाहा। ओम वाग्यजन, ओम वाग्यजन कल्पदाकु। स्वाहा। ओम मनोयजन कल्पदाकु। ओम आत्मयजन कल्पदाकु। ब्रह्मायजन कल्पदाकु। ज्योतिर्यजन कल्पदाकु। ओम सर्वयजन कल्पदाकु। ओम पुष्टयजन कल्पदाकु। ओम यज्ञयजन कल्पदाकु। अमृत संजीवनी मंत्र 11 वेळा। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् धियो यो न प्रचोदयात् मृत्युर्मोक्षमामृतात्। कालभैरवाष्टक, कालभैरवाष्टक सर्वांनी बोलायचं। श्री गणेशाय नमः। सेवमानपावनादिवन्दनं व्यालयज्ञसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे। स्वाहा। कोटिभास्करं भवानिकारकं परं नीलकण्ठनिश्चितापदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलदण्डपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं चित्रताण्डवं प्रियम्।